ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्. ஒரு நம்ம கொண்டு வர மாதிரி ஒருத்தர் வந்துருக்கா. ரொம்ப இது வேணா ரொம்ப இது பண்ணும். ஓகே. அதான் கொஞ்சம் மைக் கொஞ்சம் கொஞ்சம் பின்னாடி. ஓம் பர்வத இவாபிஜாதலிः இந்திரஜிவேஹ த்ருவத்திஷ்ட இஹராஷ்டமுதாரயா அபிதிஷ்டபதம் யதः अथरे सुहत्रमः इन्द्रैव मित्रः दुष्ट शुभमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु। ॐ शिवो नाम रूपाभ्यां या देवी सर्वमङ्गला तयो संस्मरणां पुंसां सर्वलोके मङ्गलम्। रामस्तेषां देशतेषां तस्तेषां तेषु जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके। ॐ श्रीलक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ सजीपरङ्गाभ्यां नमः। ॐ अरुन्धतीवशिष्टाभ्यां नमः। ॐ सीतारामाभ्यां नमः। ब्राह्मणेभ्यो महाभागवतेभ्यो नमो नमः। ॐ श्रीकृष्णपरब्रह्मणे नमो नमः। ॐ बृहदीश्वरकेदारेश्वराय नमः। ॐ सद्गुरुभ्यो नमः। ॐ आचार्येभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो महाजनेभ्यो नमो नमः। अयं मुहूर्तः शुभमुहूर्तोऽस्तु। सुमुहूर्तकाले अत्यन्त आनुकूल्यताबलसिद्धिरस्तु। ॐ अपवित्रं पवित्रो वा सर्वावस्थानां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षं सभाग्यामभ्यन्तरश्रुतिः। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। सम्यक् प्राणानारण्या। ॐ ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवरों ममो वार्ते समस्ते दुरितक्षयद्वारा श्री परमेश्वर आज्ञया परमेश्वर प्रीत्यर्थम् अपवित्र पवित्रो वा ॐ नो अपवित्र पवित्रो वा। मानसं नो अपवित्र पवित्र तदेव लग्नं सुदिनं तदेव। तदेव लग्नं सुदिनं तदेव धराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते प्रियं स्मरामि। ॐ या प्लीज एवरीबॉडी रिपीट। शुभे दिने शुभे दिने शोभने मुहूर्ते अद्य ब्रह्मणः तृतीयपरार्धे श्वेतवराहकल्पे वैवस्वत मन्वन्तरे अष्टाविगं सतितमे कलियुगे प्रथमे पादे क्रौञ्चद्वीपे ऐन्द्रखण्डे रमणकवर्षे समस्तदेवता ब्राह्मण हरिहर गुरुचरण सन्निधौ श्री विश्वावसुनाम संवत्सरे उत्तरायणे हेमन्त ऋतौ मकरमासे पुष्यमासे कृष्णपक्षे चतुर्दश्यां शुभतिथौ भानुवासर शुभनक्षत्र शुभलग्न शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ।